जलतरणे शकटम् आरुह्य गन्तुं तस्मात् ऐश्वर्यात् अथवा मोहात् यानेन जलमध्ये गमनं मास्तु इति तत्र जागरूकताम् उत्पादयन्ति। एतत्तु मत्स्यपुराण श्लोकः, अयं मत्स्यपुराण श्लोकः। एवञ्च पूर्वं इतिहासे जलस्थापनं कियत्कालमस्ति तटाके कूपे वा तत्कालानुरोधेन फलविशेषः पठितः श्लोकमध्ये। अयमेव विषयः मत्स्यपुराणेपि वर्तते, परन्तु तत्र अग्निष्टोमादि धर्माणां फलम् उक्तं। तत्र फले च परिवृत्तिः, अस्य यागस्य फलम् अस्य यागस्य फलम् इति तत्र साम्यं नास्ति। तेन किं ज्ञायते, एवं कर्तव्यम् इत्यस्मिन्नेव विषये आग्रहः। फलम् एतद्वा भवेत् अन्यद्वा भवेत्, फलं भवेदेव। तस्मात् एवमस्ति। तत्र मत्स्यपुराणे प्रावृत्काले स्थिते तोये अग्निष्ठोमफलं भवेत्, शरत्काले स्थितं यत् स्यात् तदुक्थफलसम्यकम्, वाजपेय अतिरात्राभ्यां हेमन्ते शिशिरे स्थितम्, अश्वमेध समं प्राह वसन्तसमये स्थितं, ग्रीष्मेऽपि तत् स्थितं तोयं राजसूयात् विशिष्यते इति क्रमेण ऋतवः सर्वेपि अत्र पठिताः। तत्तस्य तत्तत् ऋतोः काले यदि जलं तत्र तटाकमध्ये स्थीयेत तदानीम् एतादृशं फलं तत् तटाकनिर्मातुः भवेत्, प्रतिसंवत्सरं भवेत् इति फलातिशयः तत्र उच्यते। तत्र प्रावट्काले तावत् जलस्थगनं तत्र सामान्यं सर्वत्र भवेत्। तस्मात् अग्निष्टोमफलं तत्र उक्तं। ततोपि किञ्चित् कष्टतरेण अनुष्ठातव्यः अन्यो यज्ञः इति ऊर्ध्वमूर्ध्वं तत्र यज्ञस्य क्लेशाधिक्यं, तस्मात् फलाधिक्यं। तद्वत् अत्रापि धर्मे फलाधिक्यम् उच्यते। यदि वर्षाकालानन्तरं शरत्कालेपि तत्र जलं स्थीयते तदानीम् उक्तफलसम्यकं तादृश यागस्य यत्फलं तत्फलं भवेत्। ततोपि अनन्तरं शरत्कालम् अतीत्य हेमन्ते यदि स्थीयते तटाके जलं तदा वाजपेयफलं भवेत्। ततोपि अतीत्य यदि शिशिर ऋतौ स्थीयते तदानीम् अतिरात्रफलं लभेत्। ततः अनन्तरमपि वसन्तकाले जलं स्थीयते चेत् अश्वमेधफलं भवति। तदतीत्य ग्रीष्मे इदानीन्तनकाले यत् जलं स्थीयते सम्यक् वापि तटाकादिषु तदानीं राजसूयफलं भवति इति तत्र फलदानेन चोदयति। फलमपि भवति, अवश्यं भवति। फलं न भवति इति चेत् न कोऽपि कुत्रापि प्रवर्तते। कदाचित् केचित् तत्र प्रवर्तेरन्, न सर्वेषाम् एतादृशी भावना भवेत्। तस्मात् एतादृशं फलम् उक्त्वापि तटाकवापि निर्माणं तदपि गाढतया निर्माणम् इत्यादिकं तत्र स्तूयते। अन्ते च मत्स्यपुराणे एतन्महाराज विशेषधर्मान् करोति यो अत्यागमशुद्धबुद्धिः सयाति रुद्रालयम् आशुपूतः कल्पान् अनेकान् दिवि मोदते च। एवञ्च सामान्येन अनेन धर्मेण श्री रुद्रपदं गत्वा अनेककल्पकालं तत्र ससुखं वसेत् इत्यादि रूपेण तत्र धर्मः अवश्यम् अनुष्ठेयः इति तत्र उक्तम्। एवं वापीतटाकादिषु जलं सम्पादितं। तत्र जलपानम् अस्माभिरपि मनुष्यैः क्रियते, पशुपक्षिभिरपि क्रियते, सर्वैरपि प्राणिभिः क्रियते। तत्रस्थः मत्स्यानामपि तेन जीवनं भवति इति सर्वं भवति। परन्तु जलं सर्वमपि पातुं न शक्यते। तत्र अस्मान् तत्र एवम् उक्त्वा जागरूकताम् अस्माकं जनयति। सदा जलं पवित्रं स्यात् अपवित्रम् असंस्कृतं वापीकूपतटाकादौ यज्जलं स्यात् असंस्कृतम् अपेयं तद् भवेत् सर्वं पीत्वा चान्द्रमसं चरेत् इति। जलं तावत् सदा पवित्रं, तत्र दोषो
जलत्वेन रूपेण दोषः तत्र न भवति, परन्तु मिश्रणेन किञ्चित् विषयस्य संयोजनेन अथवा कालदोषेण च जले दोषः भवति। तादृशदोषयुक्तं जलं न पिबेत्। वापीकूपतटाकादौ न पिबेत्। यदि तादृशम् अपेयं जलं पीतं तदानीं चान्द्रमसं व्रतं चरेत् इति उपवासरूपोऽयं व्रतः उच्यते। किमर्थं व्रतः? तेन किं भवति इति चेत् तादृशजलबालेन कुक्षौ यो रोगः सञ्जातः अथवा कालान्तरे भवेत्, तादृशरोगाणाम् उपस्थित्यभावाय निवारणाय एतादृशं व्रतं तत्र अनुष्ठेयतया उक्तम्। एतत्तु अयं श्लोकः भविष्यपुराणे अस्ति इति भविष्यपुराणेन मया लब्धुं शक्यते। भविष्यपुराणस्थोऽयं श्लोकः इति निर्णयसिन्धौ एवम् उक्तं भवति। तथा च सामान्यं सर्वसत्त्वेभ्यः मया दत्तम् इदं जलं धर्मकामार्थमोक्षेषु साधनं स्यात् अहर्निशम् इति। दानम् अनेकानि दानानि तत्र तत्र अन्नदानं, वस्त्रदानं, सुवर्णदानं, गोदानं तत्र तत्र अधिकारिणः सन्ति, परन्तु जलदानस्य विषये सामान्यं सर्वसत्त्वेभ्यः इति यः तृषितः सः तत्र अर्हः भवति इति सर्वेषां कृते अस्माभिः तद्दानम् अवश्यं कार्यं। तेन किं जायते? धर्मार्थकाममोक्षेषु साधनं, तत्र श्रद्धा जायते इत्यर्थः। तादृशजलदानस्य रोचप्ररोचनम् एवं क्रियते अस्मिन्नेव भविष्यपुराणे। अनन्तरं श्रीमद्भागवते सर्वैः अधिगतोऽयं विषयः श्रीकृष्णस्य चरित्रे। भगवान् श्रीकृष्णः काळीयफणासु नर्तनं कृतवान् इत्ययं विषयः सुप्रसिद्धः। अतिचमत्कारितया तत्र नटनं कृतवान्। तत्र कवयः बहुधा वर्णयन्ति, गानमपि तत्र तत्र रचयन्ति, गायन्ति च। तत्र किं मूलकारणं? काळीयनर्तनेन भगवतः को लाभः? किमर्थम् अयम् एवं कृतवान् इति अयं विषयः श्रीमद्भागवते स्पष्टतया उच्यते। अत गावश्च गोपाश्च निदाघातपपीडिताः दुष्टं जलं पपुस्तस्याः तृषार्ताः विषदूषितम्। तृषार्ताः अत्यन्तपिपासायुक्ताः गावः तथा गोपालाश्च घर्मकाले कालिन्द्याः ह्रदे जलं पीतवन्तः। सद्य एव ते मृतकल्पाः भुवि अपतन्। तद्दृष्ट्वा भगवतः चिन्ता, कृष्णस्य चिन्ता आसीत्, किमत्र जातम्, अस्मिन् जले किमस्ति इति विचार्य तत्र दुष्टः कृष्णसर्पः कश्चित् अस्ति, तस्य उद्धरणोपायः अनुष्ठेयः इति मत्वा तत्र अयं श्लोकः विलोक्य दूषितां कृष्णां कृष्णः कृष्णाहिना विभुः तस्या विशुद्धिमन्विच्छन् सर्पं तम् उदवासयत्। कृष्णां दूषितां दृष्ट्वा, कृष्णा नाम यमुना, कृष्णां दूषितां दृष्ट्वा विषदोषेण दुष्टां ज्ञात्वा तस्याः यमुनायाः विशुद्धिमन्विच्छन् तं सर्पं तस्मात् बहिष्कृतवान् इति। तदर्थं महत्साहसमपि कृष्णेन कृतं। कुतः? यत्र पतन्ति उपरिगाः खगाः इत्युक्तं तत्र श्रप्यमाणपयाः यत्र पतन्त्युपरिगाः खगाः, तद् ह्रदस्य उपरि यदा पक्षिणः यान्ति ते सर्वे विषदग्धाः तत्र पतन्ति। तादृश विषदूषितं विषदुष्टं जलं तत्र पतित्वा अन्तः प्रविश्य काळीयं स्पृष्ट्वा तस्य मूर्धनि नृत्यं कृत्वा तस्य निग्रहं कृत्वा निगृहीतः सः भगवता एवम् उक्तः। नात्रस्तेयं त्वया सर्प समुद्रं यागि माचिरं स्वज्ञात्यपद्य दाराढ्यः गोनृपिर्भुज्यतां नदी। किमर्थम् इदं कार्यम् अनुष्ठितं? गोनृभिः भुज्यतां नदी। गावः मनुष्याश्च इदं जलं स्वीकुर्युः इति कृत्वा तस्मात् त्वया अत्र नस्तेयं
न केवलं भवता गन्तव्यं, ये ये भवत् ज्ञातयः पुत्राः दाराः तान् सर्वानपि सङ्गृह्य त्वया सह नीत्वा स्वकीयं रमणकद्वीपम् इति यत् स्थानमस्ति तत्प्रति व्रज इति प्रेषितम्। तेन तदैव अनन्तरं तदैव सा अमृतजला यमुना निर्विषा अभवत् इति तत्र समाप्तिः। अनेन एवं नाना स्थलानि तत्र भागवतेपि इदानीं वृक्षविषये किमपि उक्त्वा 10 निमेषेषु विरम्यते। वृक्षाणां मुख्यं कार्यम् अस्माकं जीवनोपायत्वेन प्राणदानं। वृक्षसंरक्षणेनैव अस्माकं प्राणः निर्दुष्टः भवेत्, श्वासयोग्याः भवेयुः। किञ्च अन्यच्च वृक्षसङ्घः यत्र अस्ति तत्र वृष्टिर्भवति। यत्र वृक्षाः नष्टाः भवन्ति तत्र वृष्टिनाशः भवति। तेन सस्यहानिः, तेन अन्नाभावः, तेन अस्माकं श्रमः इति क्रमेण श्रमपरम्परापि भवेत्। तत् उक्तं भविष्यपुराणे अनावृष्टिभयं यस्मात् तरूणां छेदने सति तस्मान्न छेद्या वृक्षाश्च सुपुष्पफलिनः सदा। अनावृष्ट्यादि भयं भवेत् तस्मात् वृक्षच्छेदनं न कार्यमिति। वृक्षच्छेदनं न कार्यम् इत्युक्तं वृक्षे कीदृशं प्रेम तदानीन्तनानाम् आसीत् इत्यस्मिन् विषये मार्कण्डेयपुराणे एकः श्लोकः अस्ति। तत्र मार्कण्डेय आश्रमं प्रति जैमिनिः आगच्छति। यदा कश्चित् अस्मद्गृहम् आगच्छति तदा वयं तान् उपविश्य मधुरया वाचा तान् सन्तर्प्य अनन्तरं कुशलप्रश्नं पृच्छामः। भवतः कुशलं कथमस्ति, पुत्राणां दाराणाम् इति प्रश्नः क्रियते। तद्वत् मार्कण्डेयेनापि कुशलप्रश्नः मार्कण्डेयमहर्षिणा अपि कृतः। तत् विलक्षणः अस्ति। कच्चिच्च कुशलं ब्रह्मन् आश्रमे मृगपक्षिषु वृक्षेष्वत लता गुल्म त्वक्सार तृणराजिषु। तस्य परिसरस्थितिः एतदेव। तस्मात् जैमिनिमधिकृत्य कच्चिच्च कुशलं ब्रह्मन् इत्युक्त्वा तव आश्रमे इति अनेनैव पदेन आश्रमस्थाः सर्वेपि तत्र स्वीकृताः शिष्याः ये ये सन्ति ते सर्वे। अनन्तरम् आश्रमसमीपस्थानां मृगाणां पक्षिणां च कुशलं पृच्छति। तथा वृक्षेषु अत लता गुल्म, गुल्म नाम बुश्, त्वक्सार वृक्षकाः, तदानीं तृणराजिषु तृणपर्यन्तस्य पर्यवस्थितेः तत्र कुशलप्रश्नं कृतं। तेन तेषां कीदृशस्नेहः पर्यावरणविषये, वृक्षादीनां विषये, मृगपक्षिणां विषये च आसीदिति अस्माभिः ज्ञातुं शक्यते। एवञ्च तस्मिन्नेव पुराणे कश्चित् राजा स्वकीयभार्यया साकं केनापि कारणेन विवासितः वनं प्रविष्टः। वने भार्यायाः श्रमः आसीत्। राज्ञीं दृष्ट्वा सः वदति क्षमापनयनाय, नीपस्कन्धे निवसति लसत् बर्हिबारो मयूरः दीर्घापङ्कश्च चरति च तृणं श्वद्वलेयं कुरङ्गः कुम्भेनोच्चैस्पृशति विटपं सल्लकीं कुञ्जरोऽपि कस्मै नायं कमलनयने रोचते अरण्यभागः इति तादृशम् अरण्यपरिसरं प्रदर्श्य पश्य कथमस्ति वृक्षः, तदुपरि कथं बर्हिबारेण अवसन्नः मयूरः उपविशन्नस्ति, कथमस्ति मृगः दीर्घापाङ्गयुतः तृणं चरति, कथं तत्र उन्नतकुम्भवान् गजः सल्लकी लतापर्यन्तं तत्र वृक्षस्य उपरि आरूढा लता तं स्वकरेण स्पृशति इति। तत्र वनपरिसरः तैः अत्यन्तं
रमणीयतया तद् दर्शनं कृतं तेन च दुःखापनयः अपि कृतः इति ज्ञायते। एवञ्च अग्निपुराणे तरुंश्च छेदयेद्यस्तु वृक्षांश्छायासु शीतलान् असिपत्रवने घोरे पीड्यन्ते यमकिङ्करैः। एवं वर्धितव्यस्य वृक्षस्य छेदनं येन क्रियते तस्य असिपत्रवनं नाम नरकं भवति इति। एवमेव स्कान्देऽपि अयं श्लोकः किञ्चित् विलक्षणः। नगरोपवने वृक्षान् प्रमादाद्धि चिनत्ति यः सगच्छन् नरकं नाम जिर्भणं रौद्रदर्शनम् इति। वने वृक्षच्छेदनेऽपि दोषः अग्निपुराणे उक्तः। ततोपि अधिकः दोषः नगरसमीपे ये वृक्षाः सन्ति तेषां छेदनेन हानिर्भवेत् इति कृत्वा तत्र जिर्भणं नाम गात्रस्य मर्दनं तद् भवेत्, तादृश घोरनरकं तस्य भवेत् इति तत्र उक्तम्। तस्मात् वृक्षाः सर्वेपि पूज्याः, परन्तु अश्वत्थवटवृक्षाश्च न चेतव्या कदाचन इति अग्निपुराणे पृथक्तया तेषां प्राशस्त्यम् उक्तम्। किञ्च भविष्योत्तरपुराणे श्रीकृष्णः युधिष्ठिरं प्रति एवम् अवोचत्, अहं श्रुतवान् कश्चित् पौराणिकः इमान् श्लोकान् पठित्वा वृक्षोपनिषत् इयम् इति उक्तवान्। किम् उपनिषत् इति मया तत्र बाल्ये जागरूकतया तत्र उपविष्टं, परन्तु इमे श्लोकाः येषां प्रभावः तदा मया न स्वीकृतः, इदानीं किञ्चिदिव ज्ञातुं शक्यते। प्रक्षीणतृणकाष्ठञ्च गोपैः मतितपादपं घनीभूतानि यान्यासन् काननानि वनानि च तान्याकाशनिकाशानि दृश्यन्ते अत यथा सुखं विक्रीयमाणैः काष्ठैश्च शाकैश्च वनसम्भवैः उच्छिन्नसञ्छतृणैः घोषोऽयं नगरायते। तत्र यैः वृक्षाः खण्ड्यन्ते तेषां दण्डः दातव्यः, महद्दण्डः दातव्यः इति कृष्णः वदति। वृक्षैः अस्माकं पवित्रं वायु जीवनार्थं श्वासार्थं भवति। यदि वृक्षाः छेद्यन्ते तदानीम् अस्माकं प्राणवायु ह्रासः भवेत्, तेन रोगाः भवेयुः। तद् इदानीं नगरे सर्वथा दृश्यते, सर्वत्र आरोपणं न क्रियते, परन्तु वैद्यशाला प्रकटनं तत्र भवति। अत्र भगवान् वदति, अत्र वनम् आगत्य गोपाः वृक्षां छित्त्वा कण्टशः कृत्वा तान् विक्रीय धनं सम्पादितवन्तः। इदानीं वनं किं जातं? घोषोऽयं नगरायते। घोषप्रदेशस्थोऽयं वनभागः, तस्मात् नगरतुल्यं वृक्षाभावेन नगरतुल्यं सञ्जातम्। उपरि आकाशः दृश्यते इति तान्य आकाशनिकाशानि इति आकाशदर्शनमपि यस्मिन् वने नैव भवति, तादृशं वनं वृक्षच्छेदेन एवं जातम् इति भगवान् अतीव क्लेशेन युधिष्ठिरं प्रति वदति। अयं विषयः भविष्यपुराणे पाण्डवानां वनवाससमये उक्तः दृश्यते। एवं रचेतसः इति राजानः केचन आसन्, ते जलं प्रविश्य बहुकालं तपः कृतवन्तः, जलस्तम्भं कृत्वा। अन्ते च भगवद्दर्शनं लब्ध्वा बहिरागत्य स्वकीयं राष्ट्रं दृष्टवन्तः। ते सर्वे अरण्यप्रायः, राष्ट्रम् अरण्यप्रायं जातं। क्रुद्धाः स्वतपोबलेन मुखात् वायुम् अग्निं च सृष्ट्वा तद्दग्धवन्तः। तदानीं भगवान् ब्रह्मा तथा सोमश्च आगत्य सान्त्वयामासुः। अलं दग्धैः द्रुमैर्दीनैः खिलानां शिवमस्तु वः वार्क्षी ह्येषा वराकन्या पत्नीत्वे प्रतिगृह्यताम् इति। वृक्षदाहनं न कर्तव्यम् इति कृत्वा वृक्षपालनमेव युष्माभिः कर्तव्यम्। एवं महतां वचः श्रुत्वा ते सद्य एव तत् त्यक्तवन्तः, तुष्टाः। वार्क्षी नाम कन्यां कण्डोः प्रम्लोचयां जाता इति। प्रम्लोचा नाम अप्सरसा, तस्यां जाता वार्क्षी नाम कन्या। वृक्षः त्यक्ता सा कन्या, वृक्षः तां
पालयामासुः इन्द्रश्च रक्षितवान् अतः तस्याः नाम वार्क्षी इति उक्तं कृतं तां प्रचेतोभ्यः दत्तवन्तः देवाः इति कृत्वा किमपि दत्त्वा वा समाधानं कृत्वा वृक्षच्छेदनं न कार्यम् इति अस्मात् पुराणात् अयं विषयः बहुपुराणेषु भवति। एवम् अनेके विषयाः अनन्तरं वृक्षस्थापनविषये उत्तमं 20 मध्यमं 16 स्थानान्तरं कार्यं वृक्षाणां 12 इति वृक्षस्थापनविषये एकस्य वृक्षस्य अन्यस्य वृक्षस्य मध्ये 20 पर्यन्त अवकाशः दातव्यः। हस्तः नाम एवं 1.5 फीट् 1.5 फीट् तादृश 20 पर्यन्तम् अवकाशः एवं अधमं 12 इति एवं स्थापितेषु वृक्षेषु जलसेचन विषयेपि इदं सर्वम् अग्निपुराणे वर्तते। अयं श्लोकः पठितः सायं प्रातस्तु गर्मर्तौ शीतकाले दिनान्तरे वर्षर्तौ च भुवःशोषे सेक्तव्या रोपिता द्रुमाः इति गर्मकाले सायंकाले प्रातःकाले च वारद्वयं जलसेचनं कार्यं तथा तु शीतकाले तु दिनान्तरे एकस्मिन् दिने कृत्वा अन्यत् दिनम् उक्त्वा तदनन्तरदिने कार्यम् इति। तदा वर्षर्तौ च यदा भूमिः शोषं गमिष्यति तदानीमेव जलसेचनं कार्यम् इति तत्र नियमः कृतः। तेषां पुत्रतुल्याः ते इत्यस्मिन् विषये अनेकपुराणेषु श्लोकाः सन्ति। तत्र एक एव श्लोकः इदानीं पठ्यते किं धर्मविमुखैः मर्त्यैः केवलं स्वार्थबुद्धिभिः तरुपुत्रा वरं येतु परार्थैकानुवृत्तयः। पुत्राः सर्वे स्वार्थपराः धनाद्यर्थे पितरमपि कदाचित् ते हन्युः। तादृशपुत्रेभ्यः श्रेष्ठाः पुत्राः तरुपुत्राः ते तु न हिंसेयुः परार्थैकान्तजीविनः तेषां रोपणेन महत्फलमपि भवति इत्यादि सर्वं तत्र तत्र बहुधा उक्तं। किञ्च केवलं न वृक्षेषु सर्वत्रापि प्राणिषु मैत्री सम्पाद्या इति श्रीमद्भागवते मृगोष्ट्र कर मर्काकु सरीसृप मृग मक्षिकान् आत्मनः पुत्रवत् पश्येत् तैरेषाम् अन्तरं कियत्। पुत्रापि बहुधा अस्मान् हिंसां कुर्युः तद्वत् एतेपि मृगाः सरीसृप खग मक्षिकादीनामपि दुःखं भवति तदस्माभिः सख्य एव इति। तथा च श्रीमद्भागवते अयं प्रसिद्धः स्थलविशेषः श्रीवृन्दावने स्वबालकैः सह सञ्चरन् कस्मिंश्चित् घर्मकाले वृक्षछायाम् आश्रितः श्रीकृष्णः स्वकीयान् अर्भकान् व्रजबालकान् नामतो आहूय तान् अभिमुखीकृत्य वृक्षाणां माहात्म्यम् एवं वाच निदाकार्कातपे तिग्मे छायाभिस्वाभिरात्मनः आतपत्रायितान् वीक्ष्य द्रुमानाक व्रजौकसः हे स्तोककृष्णा हे हंसो श्रीदामन् सुबल अर्जुन विशाल ऋषभ तेजस्विन् देवप्रस्थ वरूतप पश्यत एतान् महाभागान् परार्थैकान्तजीवितान् इति। अहो येषां वरं जन्म कुतः पत्र पुष्प फल छाया मूल वल्कल दारुभिः गंध निर्यास भस्म अस्ति तोक्मैः कामान् वितन्वते इति। सर्वासु अवस्थासु सर्वैरपि अवयवैः अस्माकम् उपकारिणः एते वृक्षाः इति येषां वरं जन्म इति तान् बहुधा प्रशंसितवान् श्रीकृष्णः। एवम् अनेके विषयाः सन्ति। इदानीं मया समाप्यते। अवशिष्टः एकः विषयः निमेषद्वयेन समाप्य विरम्यते। तत्र पुराणेषु सर्वत्र आरोग्यविषये दृष्टिः आसीत्। तत्र कूर्मपुराणे अयं श्लोकः अनारोग्यम् अनायुष्यम् अस्वर्ग्यञ्च अतिभोजनं
अपुण्यं लोकविद्युष्टं तस्मात् तं परिवर्जये इति भोजनविषये नियमः तत्र कृतः। तत्र अतिभोजनं न कार्यं, तेन प्रथमम् अनारोग्यं भवति, तदनन्तरम् आयुषः ह्रासः भवति, तदनन्तरं क्रमेण किमपि कर्मणा स्वर्गाद्यभावः, एवं सर्वमपि पापपर्यन्तं भवति इति अतः भोजने व्यवस्था क्रियते। किञ्च श्रीमद्भागवते अन्योपि विषयः, श्रीमद्भागवतं तावत् कैवल्यैकप्रयोजनमिति मोक्षशास्त्रमेव, तत्र अयं विषयः प्रस्तुतः। कर्मभिरेव अस्माभिः बन्धः सञ्जातः, कथं कर्म त्यज्यते, कर्मणा कथं कर्मणां नाशः भवेत् इति चेत् सर्वकर्मणः ईश्वरार्पणेन कर्मनाशः भवति, चित्तशुद्धिर्भवति, क्रमेण ज्ञानं भवति, मोक्षः भवति इति प्रसङ्गः। तत्र अयं विषयः उक्तः, आमयो यश्च भूतानां जायते येन सुव्रत तदेव ह्यामयं द्रव्यं न पुनाति चिकित्सितम्। अस्माकम् आमयः रोगः बहिस्थित कश्चन पदार्थेन भवति, तेन रोगः शरीरे जायते। आमयो यश्च भूतानां जायते येन सुव्रतः, परन्तु तादृशम् अपि द्रव्यं यदि चिकित्सितम् अन्तः प्रेष्यते तदानीं तेन रोगनिवारः क्रियते। यदि अचिकित्सितमेव अस्माभिः ज्ञात्वा वा अज्ञात्वा वा तत् स्वीक्रियते, अन्तः गच्छति, तदानीं रोगः भवति। इदानीम् अस्माभिः तदर्थमेव सूचिवेदनम्, इम्युनिकेशन् इत्यादिकं तत्र क्रियते, तेन अनेके रोगाः निवार्यन्ते पूर्वमेव। तद्वत् जागरूकतया भाव्यम् इति कर्मविषये वक्तव्यं, तत् आरोग्यविषये वदति पुराणम्। आमयो यश्च भूतानां जायते येन सुव्रत तदेव ह्यामयं द्रव्यं न पुनाति चिकित्सितं। तत्र चिकित्सितं सत् पुनाति, अचिकित्सितं सत् न पुनाति, दोषमेव अवहेत् इति अस्य व्याख्या कृता। तस्मात् परिसरविषयेषु महती दृष्टिः, सर्वत्र प्रेम इत्यादिकं पूर्वं ऋषीणां राज्ञां तथा प्रजानां च आसीत्। पुराणादिविषये तत् दृश्यते इति यथामति उक्त्वा सर्वेषां धन्यवादान् समर्प्य विरम्यते। Thank you, Professor Shrikanta Sharma, for your excellent survey of Puranic literature on this topic of ecology and environmental science in our Purana. Now may I request Dr. Kameshwari to honor Professor Shrikanta Sharma with our publications. Now the chairperson of our valedictory function, the much awaited scholar Dr. Nandita Krishna is here. I request her to occupy the chair. And before we start the valedictory function, it is our privilege to welcome one of the senior most Sanskrit scholars in this part of the country. I request Sri Ranganatha Sharma, please come over here. We would like to honor you on this occasion of our 70th anniversary celebrations. Please, Ranganatha Sharma. He has been teaching Sanskrit at various levels. He is having his own school of Surabharati Samiti in Tambaram area and training children and old people for more than 60 years. And he is 90 plus. We request Sri Kalidas, our Senior Vice President, to honor Sri Ranganatha Sharma on this occasion.
Even at this age, he comes to most of our lectures because of his interest in Sanskrit. He has written many books and also many poems in Sanskrit, and he has been awarded with many titles. And his younger brother was also professor of Sanskrit in Annamalai University, Dr. Srinivasa Sharma. He has contributed so much for Sanskrit literature. And now we switch over to the last function of this seminar, the valedictory function. And to give the valedictory address, we have got a wonderful personality, a person who is respected for her contribution in the field of Indian culture and also environmental science, that the government of India has chosen her to rewrite the history of India by making her a member of ICHR itself speaks volumes of her credentials, because I think Indians have to write their own history. We have been guided by many foreigners in our history, and also to learn our culture we look forward only to the Western scholars. A few words about Dr. Nandita Krishna. She is the founder director of C.P. Ramaswamy Iyer Foundation, Chennai. A historian, environmentalist and writer based in Chennai. She has a PhD in ancient Indian culture from the Bombay University. Madam, your university? She is the founder director of CP Art Center, CPR Institute of Indological Research, and then Shakuntala Jagannathan Museum of Kanchi, Saraswati Kendra Learning Center for Children, the Grove School, which is in Alvarpet, Chennai, Rangammal Vidyalaya in Kanchipuram, Sir C.P. Ramaswamy Iyer Memorial School, Kumbakonam, CPR Environmental Education Center, a center of excellence of the Ministry of Environment, Forests and Climatic Changes, Government of India. She has been a professor and research guide for PhD program of the University of Madras and has received several national and international awards. She is the author of several books, notable among them Sacred Plants of India, Sacred Animals of India, Books of Demons, Book of Vishnu, Madras then, Chennai now. And there was an article in the letters to the editor why the name Chennai came. Madam has also contributed in the letters to the editor of the Hindu recently. Madras, Chennai, its history and environment, painted manuscripts of Saraswati Mahal Library, arts and crafts of Tamil Nadu. Well, the list goes on and on. She has also edited books like Sacred Groves of India, a compendium, CPR Environmental Education Center's Ecological Traditions of India series, Kanchipuram, a heritage of art and religion. These are all CPR publications. She is also the editor of Eco News, Indian Journal of Environmental Education, and publisher of the Journal of Indian History and Culture. I think this should suffice to describe this great personality who has readily accepted to give us the valedictory address. And now I request Dr. Kameshwari, Director of our Research Institute, to honor Dr. Nandita Krishna. Her father, grandfather, great-grandfather, they have all contributed so much for the Kuppuswamy Sastry Research Institute, Sanskrit College, Sanskrit Academy. You can see the photo here, Sir C.P. Ramaswamy Iyer. So they have contributed there. He adorns our hall in this side. So he was one of the greatest statesmen that our country has produced. And before I invite Madam Nandita Krishna to give her valedictory address, I request Dr. Premlata to come over here to make some observation on the two-day proceedings of this seminar. Dr. Premlata got her MA degree. She is a graduate of botany. She got MA Sanskrit, and for her MPhil she worked on Amanaska Yoga of Gorakshanatha, a rare yoga text. And then for her PhD she chose a wonderful subject. It is on Sthala Vrikshas. She visited more than 200 temples
in South India and other parts of India and also in some foreign countries. And she produced a wonderful dissertation about the Stalavrikshas pertaining to so many temples and places from historical point of view, from cultural point of view, from medicinal point of view, from geographical point of view, and from sociological point of view. And it has been acclaimed as one of the best theses by the adjudicators. And Dr. Premlata would give us a brief summary of what happened during these 2 days. And then Dr. Nandita Krishna will bless us with valedictory address. Dr. Premlata, please. Namas Sabhaya, I'll be very brief because we are running out of time.